ॐ खर्वं स्थूलतनु गजेन्द्रवदनं लम्बोदरं सुन्दरं पश्यन्दं लुब्धमधुगन्धलुब्धमधुपो व्याळलोगण्डस्थलं दन्तघातविदारितारि रुद्रे सिन्दुरे शुभाकरं वन्दे शैलसुतासुतं गणपते सिद्धिप्रदो कामदं। नमो गणेश विघ्नेश गिरिजानन्दन प्रभु सर्वविघ्नविनाशाय गणाधिपतये नमः। हरि ओं सुमुखश्च गदन्तश्च कपिलो गजकर्णक लम्बोदरश्च विकटो विघ्ननाशो विनायक धूम्रकेतुगणाध्यक्षो बालचन्द्रो गजाननो। द्वादशतानि नामानि यो पठेत् शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटस्य विघ्नस्तस्य न जायते। शुक्लाम्बरं धरं देव शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्यान अपुष्पाय च पुष्पणीं बृहस्पतिस्थानमुञ्जन्दोषं नारिकेल पुनराय। ॐ पूर्णादर्विभरापत सुपर्णा पुनरापत वसन विघ्नं वः ईशमुजं सतो कृते। ॐ आकृष्ण वर्तमान अक्षताश्च सुरश्रेष्ठ कुङ्कुमाक्तो सुशोभितां मया निवेदितभक्त्यां गृहाणं परमेश्वर अक्षतां तुभ्यं समर्पयामि, नमस्करोमि। भोधिपते वरूपस्थं कर्मसागे यावत् पूजा समाप्तिस्यां तावत् त्वं स्वस्तिरो भवः। हरि ओं। फुलचण्डी। ॐ गणनात्मं गणपतिगुं हवामहे, प्रियनात्मं प्रियपतिगुं हवामहे, निधिनात्मं निधिपतिगुं हवामहे। वसो ममः आहमजाने गर्भदम्मा तमजासि गर्भदम्मा श्रीमन्महागणाधिपतिम् आवाहयामि। ध्यानार्थ पुष्पाकितं तुभ्यं समर्पयामि, नमोऽस्तु। তলে দিয়ে দেবো না, দীপরে পড়ে যাবে না ফের। ফুল জল। ওং বরুণস্য স্তম্ভনমসি, বরুণস্য স্তম্ভনমসি, বরুণস্য ঋতুসমায়तं বং বরুণায় নমঃ। বরুণায় আবস্তবয়ামি। ध्यानार्थ पुष्पाकितं तुभ्यं समर्पयामि, नमोऽस्तु। भगवाधातुन्द्र दशदिगपालभम् आवस्थापयामि। ध्यानार्थ पुष्पाकितं तुभ्यं समर्पयामि, नमस्करोमि। ଫେର କର ହରାଣୀ ନେଇଟା ସେ ମୁଇଁ ପୂଜା କରି ଆଣିବ ସେ ଆମର ଗଇଁ ଯିବେ ନ হয়। ହଁ, ବେଲେ ଗୋଟେ କାମ କର ହେନ୍ତା ହେଲେ, ଇଟା ସୁବି ଅଛି କେଁ? ର, ଠିକ୍ ଅଛି, ଗୋଟେ ମିନିଟ୍ ରହ, ମୁଇଁ ଏବେ ଫୋନ୍ କରି ଦେଖି ଟିକେ କେତେ ଦୂର ବାହାରିଲେ ଯେ। ଫୋନ୍ ହଁ, ବାହାରିଲେ ପଚାରି ଦଉଛେ, ଠିକ୍ ଅଛି। ଓଁ ଆକୃଷ୍ଣେନ ରଜସା ବର୍ତ୍ତମାନ ଓ ନିବେଶୟନ୍ନಂ ମୃତେ ମର୍ଦ୍ଦନ୍ନ ହିରଣ୍ୟଜେନ ସବିତାରଧନା ଦେବଜାତି ଭୁବନାनि ପଶ୍ୟନ୍ନಂ ନବରଜପଦନ ଆବସ୍ତବୟାମି। ध्यानार्थ पुष्पाकितं तुभ्यं समर्पयामि, नमस्करोमि। मनार फुल धर नारदमा देवी। स्थानेश्वरि नमस्तुभ्यं रूपसख्यप्रदायिनि स्थान कामपदे देवी सदा मङ्गलकारिणि। ग्रामदेवता ग्रामदेवता आवस्थापयामि। ध्यानार्थ पुष्पाकितं तुभ्यं समर्पयामि, नमोऽस्तु। ଲାଲପୁର ତମର ଇଷ୍ଟ ଦେବତା। ହ୍ୟାଲୋ, হয়, ବୋଲେ ସେ ନାନୀ ଜୁଗିଛନ୍ ନି ଗାଧବାର ଗାଧି ଗଲେ ଫେର କବାଟ ଦେଇଦେବେ। হয়, କେତେବେଳେ লাগবা? ମୁଇଁ ତମରି ପାଖେ ଅଛେ ନା, ବେଶୀ ଦୂରିଆ ନି ଯେ। କେନ୍ତା କରବା ହେନ୍ତା? ଶୁଣ ତ, ରୁଡ଼େ ରୁଡ଼େ ଖିଚଡ଼ି ଦେବନି, ଆଡ଼ୁ ଆଦେଇ ଛାଡ଼ି ହେଇକି ପଲାବ ସିଧା ରୁଣି ଲାଗବା ବୋଲମି। ଟିକେ ଶରଣ୍ୟେ ତ୍ର୍ୟମ୍ବିକେ ଗୌରୀ ନାରାୟଣୀ ନମସ୍ତେ। ଯଜମାନସ୍ୟ ଇଷ୍ଟ ଦେବତା କୁଳ ଦ୍ୱାବିଂଶ ଦେବତା ଆବସ୍ତବୟାମି। ध्यानार्थ पुष्पाकितं तुभ्यं समर्पयामि, नमोऽस्तु। चल ଟିକେ। ओं मान ज्योत हरानी विश्वमादन्ते प्राण प्रतिष्ठा वरदा भवन्तु। प्राण प्रतिष्ठा कुर्यात्। कुण्डिके रम्यो सुशोभनं दिव्यं सर्वसौख्यं करं शुभम् आसनं च मया दत्तो गृहाणं परम। आसनं नमः, पादासनं नमः। आसनं पादासनार्थे पादपाद्यं समर्पयामि, हस्तर्घ्यं समर्पयामि, अर्घ्यमाजं जलं च समर्पयामि, सर्वाङ्गे स्नानं जलं च समर्पयामि, पञ्चामृत स्नानं तुभ्यं समर्पयामि, नमस्करोमि। पुनः शुद्धोदक स्नानं तुभ्यं समर्पयामि। शुद्धोदक स्नानार्थे गुरुदि चन्दन गुरुदि सिन्दूर गन्धद्वारधराधर्षा नित्यपुष्टाकरेषिणि ईश्वरी सर्वभूतानां त्वामिहोपोहज्रं सिन्दूरि प्राग्नेषु घनासवातमन्दीव घृतस्य वाजिरुषनवाजि काष्ठवादि विभिन्नमानं फुलचावल दुपटा ब्रह्मत्र मल्लिकादि सुगन्धानि मालते प्रभु मया हृदन पुष्पाणि पूजार्थं प्रदेवृतं तव शिरसि दुर्वापत्राखितं पुष्पाखितं तुभ्यं समर्पयामि, नमस्करोमि। धूपम ओं वनस्पतिरसरतिभ्यो गन्धाढ्यासु मनोहर गृह सर्वदेवानां धूपनिमित्तं धूपं स्वाहा। दीपं ଚାଉଳ ଟିକେ ଦୀପ ତଳେ ଦେଇଦିଅ। ଚନ୍ଦ୍ରମା ମନୁଷ୍ୟ ଚକ୍ଷୁସୂର୍ଯ୍ୟଜାତ ସ୍ରୋତଦ୍ବାୟୁ ପ୍ରାଣଶ୍ଚ ମୁଖାଦଗ୍ନିରଜାତ ଧୂପଦିବାର୍ଦ୍ଧକ୍ରମକାନ୍ଦେ ଆଚମନୀୟାନି ସମର୍ପୟାମି। ଭୋଗଟେ ଦିଅ। ओं वृक्षणं वृक्षणं ते अवतारं चापुण्डं धीनुमुद्रा महामुद्रं द्रव्यो शुद्धे प्रविद्याम् आवाहित कलश आवाहित पंचदेवताभ्रम इष्टदेवताभ्रम कुलदेवताभ्रम द्वाविंशदेवताभ्रम तस्य मुखे मुखे तस्य मुखारविन्दे अमृतनैवेद्यं तुभ्यं समर्पयामि नमस्करोमि। ओम प्राणय स्वाहा पानय स्वाहा व्यानय स्वाहा उदानय समारम्भे संकल्पकाले स्मरन्त्य पकड्य स्मरन्त्यः। नमो श्री विष्णोर् विष्णोर् नमो श्री विष्णोर् विष्णोर् ठीक है। शुक्लांबरं धरं विष्णु शशिवर्णं चतुर्भुजं प्रसन्नं वदनं ध्याय सर्वविघ्न प्रशान्तये स्मुते सकलकल्याणं भारजं यत्र पुरुषोत्तम च नित्यं व्रजामि शरणमरि। शङ्खचक्रगदापाणितारधना देवजातिभुवनानि वत्सन्नं यथावेशं तस्य लज्जा लज्जा महालज्जा निवारणार्थं वस्त्रं तुभ्यं समर्पयामि नमस्कृते। वस्त्रं समर्पयामि वस्त्रान्ते आचमनीयानि समर्पयामि नमस्करोमि। চলো আর কিছু লোক থালি বুঝে যেত ভোগ থালি বুঝে যে गन्धद्वारधराधर्षा नित्यपृष्ठावरेषिणी ईश्वरी सर्वभूतानां त्वामेहो बोहज्रं सिन्धोरिव प्राघ्नेषु घनासु वाद्रन्दीव घृतस्य बाजी अरुषणबाजी काष्ठवादिविभिन्नमानहं गन्धं सहितं रोचनं तुभ्यं समर्पयामि। आभूषण चढ़े दियो। ओं अलंकरणसि भूयो अलंकरणसि मे भूया नाना परिमल द्रव्यं तुभ्यं समर्पयामि नमस्करोमि। सावित्री सत्यवानाय नमः। एषं नाना परिमल द्रव्यं तुभ्यं समर्पयामि নমস্করোমি। থালি পাখে রেখে দেখি তো অবশ্য। থালি পাখে রেখে দিও বাকিটাকে এনে তো ধরে না বেশি থালিকে থুই দিও না নানা परिमल द्रव्यं तुभ्यं समर्पयामि नमस्करोमि। मल्लि फूल चढ़े दियो। मल्लिकादि सुगन्धानि मालत्यादीनि वे प्रभु मया हृतानि पुष्पाणि पूजार्थं प्रदेवतां पुष्पाखितं तुभ्यं समर्पयामि। पुष्पान्ते धूपं ओं वृक्षणं वृक्षणं तवताळं चापगण्डं धीनुमुद्रा महामुद्रं धूपं शुद्धे प्रवर्तिता प्रियं यथावेशं गोविन्दवल्लभादेवी भक्तचैतन्यकारिणी स्नापयामि जगद्धात्री विष्णुभक्ति। श्रीलक्ष्मणभ्यो नमः। सावित्री सत्यवानाय नमः। तस्य शिरशेषं पद्मपुष्पं तुभ्यं समर्पयामि नमस्करोमि। मल्लिकादिसुगन्धानि मालत्यादीनि वे प्रभु मया हृतानि पुष्पाणि सत्यवानाय नमः। लक्ष्मीनारायणाभ्यां नमः। तव श्रेषं पद्मपुष्पं तुभ्यं समर्पयामि नमस्करोमि। भुक्ति सोहाग सतीमाने पुच्छन्ते सावित्री समने হস্তিনা রাজ্যের রমণীয়ে ব্রত পালিলে অভিপ্রায় দেখে যুধিষ্ঠি আচম্বিত পুছন্তি এ ওসার তত্ত্ব। দ্রৌপদী কহি ন পারিলে বিনয়ে কুন্তিঙ্গু পুছিলে কুন্তি বইলে শুণ পুত্র তত্ত্ব জান। চলো।